జాతకంలో గ్రహదోషాలు ఉన్నప్పుడు బ్రహ్మాండ పురాణాన్ని అనుసరించి గ్రహశాంతికై మంత్రజపాలు నిర్దేశించబడ్డాయి. ఈ మంత్రాలను స్వయంగా జపం చెయ్యడం వల్ల గాని లేదా మంత్రజపం జరిపించేటప్పుడు స్వయంగా వినడం వల్ల గాని ఆ మంత్రతరంగాల ప్రభావం మనపై పనిచేసి అనుకూలమైన ఫలితాలను ఇస్తుంది. వేకువజామునే నిద్రలేచి మీ పూజా మందిరంలో దీపారాధన చేసి విఘ్నేశ్వరుణ్ణి, మీ ఇష్టదేవతలను పూజించి ఈ మంత్రజపం ప్రారంభించండి. బ్రహ్మాండ పురాణాన్ని అనుసరించి కేతుగ్రహ దోష నివారణకు కేతుగ్రహ పీడాహర స్తోత్రాన్ని 7000 సార్లు జపం చెయ్యాలి. కేతుగ్రహ పీడాహర స్తోత్రం. అనేక రూప వర్ణైచ శతశోధసహస్రశః ఉత్పాత రూపో జగతాం పీడాం హరతు మే తమః. దీని అర్థం ఏమిటంటే, ఓ కేతుగ్రహమా, అనేక రూపాలు అనేక వర్ణాలు కలిగి ఉన్నవాడివి నీవు. ఈ జగత్తులో ప్రకృతి వైపరీత్యాలను కలిగించి వందల వేల సార్లు శుద్ధి చేసేవాడివి నీవే. నా జాతక దోషం వలన కలిగిన ఇబ్బందులను కష్టాలను దయతో తొలగించి కాలాన్ని అనుకూలింపజేసి నన్ను అనుగ్రహించు. ఈ స్తోత్రాన్ని ఉచ్చారణ దోషాలు లేకుండా పఠించగలిగితే స్వయంగా జపం చెయ్యండి, లేదా ఈ జపం వింటూ ఆ కేతుగ్రహాన్ని భక్తిగా స్మరించినా అంతే ఫలితం ఉంటుంది. కేతుగ్రహ పీడాహర స్తోత్రాన్ని ఇందులో 500 సార్లు జపించి మీకు అందించడం జరిగింది. ఈ వీడియోను 2 సార్లు వింటే 1000 జపం పూర్తి చేసినట్టే. 7 రోజులు ఇలా చేస్తే 7000 జపం పూర్తవుతుంది. లేదా రోజుకి ఒకేసారి వింటే 14 రోజుల్లో జపం పూర్తవుతుంది. మీ అనుకూలతను బట్టి జపాన్ని పూర్తి చేసి కేతుగ్రహ అనుకూలత పొందండి. జపం చేసినన్ని రోజులు శాకాహారాన్ని, బ్రహ్మచర్యాన్ని నియమంగా పాటించండి. జపం పూర్తయ్యాక వచ్చే సోమవారం రోజు కేజింపావుకి తక్కువ కాకుండా ఉలవలు, మీకు తోచిన దక్షిణ బ్రాహ్మణునకు దానం ఇవ్వండి. అనేక రూప వర్ణైచ శతశోధసహస్రశః ఉత్పాత రూపో జగతాం పీడాం హరతు మే తమః. అనేక రూప వర్ణైచ శతశోధసహస్రశః ఉత్పాత రూపో జగతాం పీడాం హరతు మే తమః. అనేక రూప వర్ణైచ శతశోధసహస్రశః ఉత్పాత రూపో జగతాం పీడాం హరతు మే తమః. అనేక రూప వర్ణైచ శతశోధసహస్రశః ఉత్పాత రూపో జగతాం పీడాం హరతు మే తమః. అనేక రూప వర్ణైచ శతశోధసహస్రశః ఉత్పాత రూపో జగతాం పీడాం హరతు మే తమః. అనేక రూప వర్ణైచ శతశోధసహస్రశః ఉత్పాత రూపో జగతాం పీడాం హరతు మే తమః. అనేక రూప వర్ణైచ శతశోధసహస్రశః ఉత్పాత రూపో జగతాం పీడాం హరతు మే తమః. అనేక రూప వర్ణైచ శతశోధసహస్రశః ఉత్పాత రూపో జగతాం పీడాం హరతు మే తమః. అనేక రూప వర్ణైచ శతశోధసహస్రశః ఉత్పాత రూపో జగతాం పీడాం హరతు మే తమః. అనేక రూప వర్ణైచ శతశోధసహస్రశః ఉత్పాత రూపో జగతాం పీడాం హరతు మే తమః. అనేక రూప వర్ణైచ శతశోధసహస్రశః ఉత్పాత రూపో జగతాం పీడాం హరతు మే తమః. అనేక రూప వర్ణైచ శతశోధసహస్రశః ఉత్పాత రూపో జగతాం పీడాం హరతు మే తమః. అనేక రూప వర్ణైచ శతశోధసహస్రశః ఉత్పాత రూపో జగతాం పీడాం హరతు మే తమః. అనేక రూప వర్ణైచ శతశోధసహస్రశః ఉత్పాత రూపో జగతాం పీడాం హరతు మే తమః. అనేక రూప వర్ణైచ శతశోధసహస్రశః ఉత్పాత రూపో జగతాం పీడాం హరతు మే తమః. అనేక రూప వర్ణైచ శతశోధసహస్రశః ఉత్పాత రూపో జగతాం పీడాం హరతు మే తమః. అనేక రూప వర్ణైచ శతశోధసహస్రశః ఉత్పాత రూపో జగతాం పీడాం హరతు మే తమః. అనేక రూప వర్ణైచ శతశోధసహస్రశః ఉత్పాత రూపో జగతాం పీడాం హరతు మే తమః. అనేక రూప వర్ణైచ శతశోధసహస్రశః. उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोधसहस्रशः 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 उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोधसहस्रशः। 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 उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोधसहस्रशः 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 उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोधसहस्रशः। उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोधसहस्रशः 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 उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोधसहस्रशः। उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोदसहस्रशः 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 उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोधसहस्रशः। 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 उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोधसहस्रशः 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 उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोधसहस्रशः। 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 उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशो दशसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशो दशसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशो दशसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशो दशसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशो दशसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशो दशसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशो दशसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशो दशसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशो दशसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशो दशसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशो दशसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशो दशसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशो दशसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशो दशसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशो दशसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशो दशसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशो दशसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशो दशसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशो दशसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशो दशसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशो दशसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशो दशसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशो दशसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशो दशसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशो दशसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशो दशसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशो दशसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशो दशसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशो दशसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशो दशसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशो दशसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशो दशसहस्रशः। उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशो दशसहस्रशः। उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशो दशसहस्रशः। उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशो दशसहस्रशः। उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशो दशसहस्रशः। उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशो दशसहस्रशः। उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशो दशसहस्रशः। उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशो दशसहस्रशः। उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशो दशसहस्रशः। उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशो दशसहस्रशः। उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशो दशसहस्रशः। उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशो दशसहस्रशः। उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशो दशसहस्रशः। उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशो दशसहस्रशः। उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशो दशसहस्रशः। उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशो दशसहस्रशः। उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशो दशसहस्रशः। उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशो दशसहस्रशः। उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशो दशसहस्रशः। उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशो दशसहस्रशः। उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशो दशसहस्रशः। उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशो दशसहस्रशः। उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशो दशसहस्रशः। उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशो दशसहस्रशः। उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशो दशसहस्रशः। उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशो दशसहस्रशः। उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशो दशसहस्रशः। उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशो दशसहस्रशः। उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशो दशसहस्रशः। उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशो दशसहस्रशः। उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशो दशसहस्रशः। उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशो दशसहस्रशः। उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशो दशसहस्रशः। उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोदसहस्रशः। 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 उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोदसहस्रशः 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 उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोदसहस्रशः। उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोधसहस्रशः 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 उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोधसहस्रशः। उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोधसहस्रशः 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 उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोधसहस्रशः। उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोधसहस्रशः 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 उत्पातरूपो जगतां पीडां हरतु मे तमः।